ओम मनित्रयं नमस्कृत्य युक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कारकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र नवमः पाठः गतपाठः प्रवृत्तः। अस्मिन् नवमे पाठे तत्र अकथितञ्च इति सूत्रस्य अन्यान्यपि उदाहरणानि तत्र अस्माभिः दृष्टानि। तत्र माणवकं धर्मं ब्रूते शास्ति वा इति तत्र विगतपाठे एव अस्य उदाहरणस्य आरम्भः जातः आसीत्। गतपाठे तु प्राचीनानां मते अत्र कथं बोधः भवति इति अयं विषयः दृष्टः। किञ्च जीधातु सम्बद्धम् उदाहरणं शतं जयति देवदत्तम् इति। तत्र देवदत्तस्य अपादानत्वेन अविवक्षायां कर्मत्वं सम्पद्यते। ततः मथ धातोः योगे मथि इति धातोः योगे सुधां क्षीरनिधिं मथ्नाति इति पठितम्। तत्र क्षीरनिधिः यः भवति तस्य अपादानत्वेन अविवक्षा भवति, कर्मत्वं सम्पद्यते। ततः देवदत्तं शतं मुष्णाति, यज्ञदत्तः देवदत्तात् शतं मुष्णाति इति वस्तुतः भवति, परन्तु अपादानस्य विवक्षायां कर्मत्वम् अत्र भवति। एवञ्च ग्रामम् अजां नयति हरति कर्षति वा इति नी इत्यादीनां धातूनां योगे अपि तत्र अधिकरणभूतः यः ग्रामः तस्य अधिकरणत्वेन अविवक्षायां कर्मत्वं सम्पद्यते। ततश्च अर्थनिबन्धना इयं संज्ञा इति तत्र कश्चन सिद्धान्तः प्रकृतसूत्रे कैयटादिसम्मतः पठितः। नाम परिगणिताः कारिकायां ये 16 धातवः तैः धातुभिः समानः अर्थः येषाम् अन्येषां धातूनां तेऽपि अत्र द्विकर्मकधातुत्वेन ग्राह्याः। तेन बलिं भिक्षते, वसुधां, माणवकं धर्मं भाषते, अभिधत्ते, वक्ति इत्यादि नाम इत्यादीनि अन्यानि अपि उदाहरणानि तत्र सिद्ध्यन्ति, अन्येपि प्रयोगाः तत्र सङ्गच्छन्ते इति। ततः कारकस्य नाम अविवक्षितत्वं कारकस्य एव भवेत्, कारकभिन्नस्य सम्बन्धादेः न भवेत्, सम्बन्धस्य न भवेत्। अतः एव माणवकस्य पितरं पन्थानं पृच्छति, तत्र माणवकः कर्मत्वं न प्राप्नोति, सम्बन्धत्वेन षष्ठी एव तत्र। तदनन्तरं वार्तिकम् अस्माभिः एकं पठितम्। अकर्मकधातुभिर्योगे देशः कालो भावो गन्तव्योऽध्वा च कर्मसंज्ञक इति वाच्यम् इति इदं वार्तिकम् अस्माभिः पठितम्। अस्मिन् वार्तिके तत्र यद्यपि यानि उदाहरणानि उक्तानि वर्तन्ते तानि सर्वाणि अस्माभिः दृष्टानि, परन्तु अन्येपि केचन विचाराः
ग्रन्थान्तरीयाः व्याख्यात्र उच्यमानाः वर्तन्ते ते अस्माभिः अत्र द्रष्टव्याः वर्तन्ते। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इमाः आसन्। गोदोहमिति दोहनं दोहः भावे घञ् भावो धात्वर्थः गोदोहनकालोऽत्र विवक्षितः न चेह कालत्वादेव सिद्धिः शङ्क्या अहोरात्रसमूहस्य मासादेरेव तत्र गृह्णात् गन्तव्यत्वेन अध्वनः विशेषितत्वात् नियतपरिमाणः क्रोशादिरेव गृह्यते इति अभिप्रेत्य उदाहरति। क्रोशमासते गन्तव्यत्वविशेषणात् अध्वन्यास आस्ते इत्यत्र न भवति इति एतावत्पर्यन्तं व्याख्या अपि अस्माभिः स्पृष्टा। इतः अग्रे अस्माभिः एतद्वार्तिकसम्बद्धाः सन्ति ये विचाराः ते श्रोतव्याः वर्तन्ते, यथामति अवगन्तुं यत्नः च कर्तव्यः वर्तते। यद्यपि मूलस्य सामान्यतया अवगमनाय एतावत्पर्यन्तम् उदाहरणसहितं यावद् विवरणम् अस्य एतद्वार्तिकसम्बद्धम् अस्माभिः श्रुतं तत्तु सम्पन्नम् इति एतावान् विशेषः गते पाठे प्रवृत्तः। अयं च नवमः पाठः कारकप्रकरणस्यास्य अस्माकं क्रमे प्रवृत्तः। अधुना तावत् कारकप्रकरणस्यास्य दशमः पाठः अस्माकं क्रमे अग्रे आरब्धो भवति। तत्र दशमे अस्मिन् पाठे व्याख्याम् अनुसरामः। पश्यन्तु, आदौ व्याख्याम् अनुसरामः। पश्यन्तु किं कथयति। अनत्यन्तसंयोगार्थमिदं वार्तिकम्। इदं वार्तिकम् अनत्यन्तसंयोगार्थं वर्तते। इदं वचनं तत्र कालाध्वनोरत्यन्तसंयोगे इति सूत्रम् अग्रे पठिष्यते। तस्य सूत्रस्य सामान्येन अर्थः यदि अस्माभिः ज्ञातः स्यात् तदा अत्र स्पष्टता भवति। एवं खलु। तत्र अग्रे अस्माभिः उदाहरणानि पठिष्यन्ते। क्रोशङ्कुटिला नदी मासम् अधीते। तत्र कस्याश्चित् क्रियायाः अत्यन्तसंयोगः नाम अनवरतत्वं भवति, मध्ये विच्छेदो न भवति। तदेव अत्यन्तसंयोगः तत्र अपेक्षितः। अत्र तु अत्यन्तसंयोगः न। यद्यपि इमानि सर्वाणि अपि उदाहरणानि कालाध्वनोरत्यन्तसंयोगे इत्यनेन साधयितुं शक्यन्ते, अथवा प्रकृतकालवाचकः ये शब्दः कालचर्चा या कृता अथवा अध्वनः चर्चा या कृता तयोः सन्दर्भे कालाध्वनोरत्यन्तसंयोगे इत्यनेनैव द्वितीया वक्तुं शक्यते। परन्तु कालाध्वनोरत्यन्तसंयोगे इत्यत्र नाम अत्यन्तसंयोगः अपेक्षितः भवति। प्रकृते अनत्यन्तसंयोगे अपि द्वितीया भवतु इत्येतदर्थं वार्तिकम् उक्तं वर्तते। कथयति किमुक्तम् अत्यन्तसंयोगे तु कालाध्वनोरत्यन्तसंयोगे इत्येव सिद्धमिति प्राचीनानुसारी पन्थाः प्राचीनाः तथा अभिप्रयन्ति। एवं खलु। कथयति अग्रे वस्तुतस्तु अकर्मकधातुभिर्योगे इत्यादि वचनं भाष्ये न दृश्यते। एतद् वार्तिकमेव भाष्ये नास्ति वस्तुतः इति कथयति। किन्तु अकर्मकधातूनां कथं द्विकर्मकत्वम् इत्याशङ्कायां कालभावाद्धगन्तव्याः
कर्मसंज्ञा हि अकर्मणां देशश्च इत्युक्तं भाष्ये। अतः भाष्यस्य एतद् वचनं पुरस्कृत्य एव कदाचित् इदं वार्तिकत्वेन कल्पितं भट्टोजिदीक्षितेन इति भाति, अथवा इति व्याख्यातुः कथयितुम् अत्र इष्टं वर्तते। अस्तु, अग्रे कथयति। हि शब्दघटितत्वादिकं हि शब्दघटितत्वाद् इदं न विधायकम्। तत्र कालभावाध्वगन्तव्याः कर्मसंज्ञा हि अकर्मणाम् इत्युक्तं खलु। तर्हि तत्र अपि च देशश्च, नाम भाष्ये एषा पङ्क्तिः या उच्यते तत्र हि शब्दः यः पठितः तद् हि शब्दघटितत्वात् इदं न विधायकं, किन्तु अनुवादकमेव। नाम इदं वार्तिकं पृथक्तया विधायकं नास्ति, अनुवादकमेव। नाम कालाध्वनोरत्यन्तसंयोगे इत्यनेन यदुक्तं तस्य अनुवादः एव वर्तते, पुनः कथनमेव तत्र सन्दर्भे क्वचित् वर्तते इति कथयति। तथा हि कुरून् स्वपिति इत्यादौ स्वापादिक्रियया कुर्वादीन् व्याप्नोति इत्यर्थः। धातूनामनेकार्थतया कदाचित् तेषां स्वापादिकरणव्यापनेऽपि वृत्तेः। नाम धातूनाम् अनेकार्थत्वात् अत्र उदाहरणानि वक्तुं शक्यन्ते इमानि। ततश्च कर्तुरीप्सितम् इत्येव सिद्धं न, कर्तुरीप्सितं कर्म इत्यनेन एव अत्र धातूनां स्वपादिधातूनाम् अर्थान्तरं पुरस्कृत्य कर्मत्वं वक्तुं शक्यते। कथयति। यदा तु स्वापादिधातूनां स्वापादौ एव वृत्तिः न तु व्याप्तिपर्यन्ते, तदा कुरुषु स्वपिति मासे आस्ते इति अधिकरणत्वमेव, तदा सप्तमी प्रयोक्तव्या एव इति कथयति। एतच्च अकथितञ्च इत्यत्र कालाध्वनोरत्यन्तसंयोगे इत्यत्र च भाष्ये स्पष्टं भाष्ये कृतः उक्तं वर्तते इति कथयति। अतएव समान् समां विजायते इति सूत्रे समायान् समायां विजायते इति विग्रहकथनं भाष्ये सङ्गच्छते। अन्यथा द्वितीया प्रसङ्गात्, तत्र द्वितीया स्यात् इति। द्वितीया प्रसङ्गात् वा अप्रसङ्गात् वा द्रष्टव्यं। समां समां विजायते इत्यत्र कः विचारः तद्धितेषु पठिष्यते। एवं खलु इति विग्रहकथनं भाष्ये, नाम इदं विग्रहकथनं भाष्यस्य सङ्गच्छते इति भावः। तत्र विजायते इति अकर्मकत्वं भजते खलु, तथापि तत्र द्वितीया वर्तते इति। एवं खलु। अन्यथा द्वितीया प्रसङ्गात्, तर्हि द्वितीया अप्रसङ्गो वा प्रसङ्गो वा इति अत्र विग्रहः द्रष्टव्यः। द्वितीया प्रसङ्गः एव स्यात् कथयति। अतएव लकारार्थप्रक्रियायाम् अत्यन्तापह्नवे लिड् वक्तव्यः इत्यत्र कलिङ्गेषु अवात्सीः नाहं कलिङ्गान् जगाम इति मूलकृत उदाहृते वाक्ये कलिङ्गेषु इति सप्तमी सङ्गच्छते इति। कलिङ्गेषु अवात्सीः, तर्हि तत्रापि कलिङ्गान् अवात्सीः इति कुतः नोक्तवान्? अतः एवं धातूनाम् अर्थभेदं पुरस्कृत्य प्रकृते तदेव उक्तं खलु। स्वापादीनां तत्र स्वापादावेव वृत्तिः भवति, न तु व्याप्तिपर्यन्ते। तदा कुरुषु स्वपिति मासे आस्ते इत्यपि भवितुम् अर्हति। तद्वत् प्रकृते एते अयमपि प्रयोगः नाम मूलकृत उदाहृते, नाम मूलकृत भट्टोजिदीक्षितेन अग्रे इदम् उदाहरणम् अग्रे प्रदास्यते, तत्र अपि सप्तमी अतएव सङ्गच्छते। अतः सर्वात्मना अत्र द्वितीया एव इति नास्ति इति अत्रत्यः आशयः। उक्तञ्च हरिणा कालभावाद्धदेशानाम्
इति शब्देन्दुशेखरे प्रपञ्चितं। नाम भर्तृहरेः अपि तत्र प्रमाणं वर्तते। वस्तुतः भाष्यस्य एतादृशं व्यवहारं दृष्ट्वा, नाम अकर्मकधातूनां योगे अपि क्वचित् द्वितीया दृश्यमाना वर्तते। भर्तृहरिः अपि तत्र कालभावाद्वदेशानाम् अन्तर्भूतक्रियान्तरैः सर्वैः अकर्मकयोगे कर्मत्वम् उपजायते इति कथयन्नस्ति। अतः एतादृशानि सर्वाणि तत्त्वानि सङ्गृह्य अध्येतॄणां कृते सरलता भवतु। ते कदाचित् भर्तृहरिमहोदयस्य भाष्यस्य च आशयं अवगन्तुं कष्टम् अनुभवेयुः। अतः सरलतया एतेषाम् अपि कार्यं सिद्धं भवतु। अत्र अस्माकम् इदं अपेक्षितानि उदाहरणानि अपि लभ्येरन् सिद्धेयुः इति कृत्वा एकम् आहत्य सिद्धान्तपरं वार्तिकमेव कल्पितवान् भट्टोजिदीक्षितः। इदं वार्तिकत्वेन भाष्ये तु नास्ति, इदं वार्तिकसंरचनं भट्टोजिदीक्षितस्य एव वर्तते इति आहत्य अत्र प्रतिपादितं वर्तते। प्रयोगास्तु सन्ति, प्रयोगाः न सन्ति इति नास्ति। कुरून् स्वपिति इत्यपि वर्तते, कुरुषु स्वपिति इत्यपि उभयथा अपि भवितुम् अर्हति। अतः अकर्मकधातोः योगे सर्वात्मना तत्र कर्मत्वात् द्वितीयैव वक्तव्या इति नास्ति। तत्र विवक्षाभेदेन तत्र अधिकरणत्वमपि उपजायते। विस्तरार्थं तु शब्देन्दुशेखरः इति ग्रन्थः अत्र अस्माभिः द्रष्टव्यः भवेत्। भवतु नाम इदानीं वयम् अग्रिमं कर्मसंज्ञाविधायकं सूत्रं पठामः। एतावता अस्माभिः कर्तुरीप्सिततमं कर्म तथा युक्तं चानीप्सितम् अकथितं च इति इमानि त्रीणि सूत्राणि तत्र पठितानि कर्मसंज्ञाविधायकानि। अधुना अग्रिमं सूत्रं भवति। व्याख्याता कथयति गतिबुद्धि, मूले पश्यन्तु, गतिबुद्धिप्रत्यवसानार्थशब्दकर्मा कर्मकाणामणिकर्तासणम् इति। एवं खलु? तत्र सूत्रस्य पदपरिचयः आदौ प्राप्तव्यः। तत्र गतिबुद्धिप्रत्यवसानार्थशब्दकर्मा कर्मकाणाम् इति षष्ठ्यन्तम् एकं पदं भवति, प्रथमं पदं। ततश्च तत्र अणिकर्ता अणिकर्ता, अणौकर्ता अणिकर्ता इति अग्रिमं पदं भवति। प्रथमाविभक्तेः एकवचनान्तम् एकमेव पदं भवति अणिकर्ता। तस्य विग्रहः इतोपि द्रष्टव्यः भविष्यति। सः इति प्रथमान्तं, तच्छब्दस्य प्रथमान्तम् अणौ इति सप्तम्यन्तं। समीचीनं। तत्र प्रथमपदे विग्रहं पश्यामः। गतिश्च बुद्धिश्च, व्याख्याता कथयन्नस्ति, गतिश्च बुद्धिश्च प्रत्यवसानञ्च, गतिबुद्धिप्रत्यवसानानि। व्याख्याता कथयति तानि इति द्वन्द्वः, नाम अत्र द्वन्द्वो वर्तते। एवं खलु? कथयति प्रत्यवसानं भक्षणम्। अस्तु अस्तु अस्तु, तदा आम्, अर्थस्पष्टतां कुर्वन्नस्ति। अग्रे विग्रहमपि कथयन्नस्ति, पश्यामः। प्रत्यवसानं भक्षणम्, एवं खलु? गतिबुद्धिप्रत्यवसानानि अर्थो येषाम् इति विग्रहः, एवं खलु? तर्हि इतरेतरयोगद्वन्द्वगर्भबहुव्रीहिः अत्र वर्तते। ते गतिबुद्धिप्रत्यवसानार्थाः, तेषां गतिबुद्धिप्रत्यवसानार्थः नैव, परन्तु अत्र अन्योपि विषयः अस्ति खलु, शब्दकर्माणि। आमामां, सम्यक् सम्यक् कथयति। शब्दः कर्म येषां ते शब्दकर्माणः तेषाम् इति बहुव्रीहिः। शब्दकर्म अग्रे अकर्मक इति अपि अस्ति खलु मूले।
अविद्यमानं कर्म येषान्ते अकर्मकाः। तर्हि आहत्य अत्र कथं विग्रहः? गतिश्च बुद्धिश्च प्रत्यवसानार्थश्च शब्दकर्मा च अकर्मकञ्च अथवा अकर्मकश्च। गतिबुद्धिप्रत्यवसानार्थशब्दकर्मा कर्मकाणां शब्दकर्मा कर्मकाणि वा न वा तेषां गतिबुद्धिप्रत्यवसानार्थशब्दकर्मा कर्मकाणाम् इति एवं खलु। अतः अत्र गत्यर्थः बुद्ध्यर्थः प्रत्यवसानार्थः शब्दकर्मार्थः अकर्मार्थः अकर्मकार्थः एवं पञ्चशाः अर्थाः उक्ताः वर्तन्ते। व्याख्याता कथयति अविद्यमानं कर्म येषां ते अकर्मकाः। उभयत्रापि कर्मशब्दः कारकपरः। कर्तुरीप्सितं कर्म तथा युक्तं च अनीप्सितम् अथवा अकथितं च इत्यादिभिः यत् कर्म पठितम् अस्माभिः तत्कर्म नात्र। अयं तु कारकपरः वर्तते। उभयत्रापि कारकपरः करोति इति कारकं कारकपरः कर्मशब्दः वर्तते। आहत्य इदानीं विग्रहं व्याख्याता कथयति गतिबुद्धिप्रत्यवसानार्थाश्च शब्दकर्माणश्च अकर्मकाश्च एवमपि विगृहीतुं शक्यते। तेषाम् इति द्वन्द्वः। तर्हि तदेव इतरेतरयोगद्वन्द्वबहुव्रीहिगर्भ इतरेतरयोगद्वन्द्वसमासः। अर्थात् अत्र अस्य इतरेतरयोगद्वन्द्वस्य मध्ये अस्माभिः इतरेतरयोगद्वन्द्वोऽपि दृष्टः। गतिबुद्धिप्रत्यवसानार्थ इति अस्मिन् नाम एतावान् भागः एकः स्वीकृतः। तदनन्तरं तत्रैव आदौ द्वन्द्वः तदनन्तरं बहुव्रीहिः तत्रापि ततः पुनः अत्र शब्दकर्माणः इत्यत्रापि बहुव्रीहिः स्वीकृतः अकर्मकाणाम् इत्यत्रापि बहुव्रीहिः स्वीकृतः। अतः तादृशं विशिष्टम् इदं पदं वर्तते। व्याख्याता कथयति गतिबुद्धिप्रत्यवसानार्थाश्च शब्दकर्माणश्च अकर्मकाश्च तेषां द्वन्द्वः अस्तु। अणौ कर्ता इति कथयति। परन्तु ततः अपि पूर्वमत्र कथं विग्रहः न णिः अणिः एवं खलु। न णिः अणिः अणौ कर्ता अणिकर्ता इति विग्रहः। यच्छब्दोऽध्याहार्यः नाम यच्छब्दस्य अध्याहारः अत्र कर्तव्यः। तस्मिन् कथयति तदाह गत्याद्यर्थानाम् इत्यादि एवं खलु। तत्र मूले इदानीं सूत्रार्थः द्रष्टव्यः। गत्याद्यर्थानां शब्दकर्मणाम् अकर्मकाणां च आणौ गत्याद्यर्थः के नाम गतिबुद्धि प्रत्यवसानार्थः एवं खलु। आहत्य अत्र नाम एतत् धातूनां विषये उच्यमानं वर्तते। गत्यर्थकः यदि धातुः भवति बुद्ध्यर्थको वा भवति प्रत्यवसानार्थको वा भवति कर्मार्थको वा भवति अकर्मकः च यदि धातुः भवति। कथयति सूत्रार्थं पुनः अवलोक्यतां गत्याद्यर्थानां शब्दकर्मणाम् अकर्मकाणाञ्च अणौ यः कर्ता सः अणौ कर्म स्यात्। अणु अर्थात् अण्यन्तावस्थायां यः कर्ता सः कर्ता ण्यन्तावस्थायां कर्म भवति। इतोपि सरलतया कथयामि यदि तत्र णिजन्तं क्रियापदं यद्भवति तस्मिन् वाक्ये यत् अणिजन्तं नाम अणिजन्तं यत् क्रियापदं न भवति
तस्मिन् वाक्ये यः कर्ता भवति सः कर्ता णिजन्तक्रियापदयुक्ते वाक्ये कर्म सम्पद्यते। तत्र इतः अग्रे व्याख्यायां प्रवेशः भवतु, ग्रन्थे उक्तानि उदाहरणानि अस्माभिः अवलोकितानि भवन्तु। इतः पूर्वमेव सरलेन एकेन उदाहरणेन अत्र भवतां पुरतः अस्य अहं नाम सूत्रार्थस्य सङ्गतिं करोमि। छात्रः पठति, छात्रः कर्ता वर्तते, पठति इति क्रिया वर्तते। एषा क्रिया अण्यन्तावस्थायां वर्तते, अर्थात् णिजन्तक्रिया एषा नास्ति। प्रेरणादौ णिच् प्रत्ययः प्रयुज्यते इति वयं जानीमः। यथा पठति पाठयति, लिखति लेखयति, गच्छति गमयति इत्याद्येवं, ददाति दापयति एवं रीत्या। तर्हि तत्र छात्रः पठति इत्यत्र कर्ता छात्रः, क्रिया पठति, तस्याः क्रियायाः कर्ता छात्रः। अयं कर्ता अणौ कर्ता वर्तते, नाम अणिकर्ता वर्तते। नणिः अणिः, नणिः अणिः, अणौ कर्ता अणिकर्ता, एवं खलु अस्माभिः विग्रहः कृतः। अर्थात् अण्यन्तावस्थायां यः कर्ता वर्तते, अत्र छात्रः अण्यन्तावस्थायां कर्ता वर्तते। यतोहि पठति इति क्रियापदं णिजन्तं नास्ति, अणिजन्तं वर्तते इति भावः। सः कर्ता तत्र ण्यन्तावस्थायां कर्म सम्पद्यते। इदानीम् एतदेव वाक्यम् अहं णिजन्तत्वेन वदामि। अत्र तर्हि णिजन्तत्वेन यदा इदं वाक्यं वक्तव्यं तर्हि अत्र एकं पदम् इतोपि आगमिष्यति। किं तद्? तत्र अध्यापकः छात्रं पाठयति, समीचीनम्। इदानीं छात्रः पठति, अध्यापकः छात्रं पाठयति, भवन्तः अत्र स्पष्टतया द्रष्टुं शक्नुवन्ति। छात्रः पठति इति वाक्ये छात्रः कर्ता आसीत्, अध्यापकः छात्रं पाठयति, अधुना अयं छात्रः कर्मत्वेन श्रूयमाणः वर्तते, अत एव तत्र कर्मणि द्वितीया इति दृश्यमानं वर्तते। एवं खलु? तथा चेत् प्रकृते अध्यापकः कः इति चेत् अध्यापकः कर्ता। अत्र वस्तुतः कर्तृद्वयम्, एकः प्रयोजककर्ता, अपरः प्रयोज्यकर्ता। प्रयोजयति यः सः प्रयोजकः, सः कः? अध्यापकः। कं प्रयोजयति? सः छात्रं प्रयोजयति। कस्मिन् कर्मणि प्रयोजयति? पठनकर्मणि प्रयोजयति। अतः छात्रः प्रयोज्यकर्ता भवति। अयं प्रयोज्यकर्ता अण्यन्तावस्थायां कर्म सम्पद्यते इति भावः। अतः ण्यन्तावस्थायां भवन्तः एतं छात्रं कर्म तु कथयिष्यन्ति एव, परन्तु अयं छात्रः प्रयोज्यकर्ता अपि वर्तते। प्रयोजककर्ता तत्र अध्यापकः वर्तते। अस्य प्रयोजकस्य हेतुः इति अपि नाम अस्माभिः अग्रे पठिष्यते। तत्प्रयोजको हेतुश्च इति। सम्यक्। एवं तर्हि पश्यन्तु, अत्र अण्यन्तावस्थायां नाम अणौ यः कर्ता आसीत् अस्ति, कः? छात्रः। सः ण्यन्तावस्थायां कर्म सम्पद्यते। एतदेव कार्यम् एतेन सूत्रेण क्रियमाणं वर्तते, परन्तु अपेक्षितानां धातूनां योगे एव। सः धातुः ततः नाम अत्र या क्रिया भवति
सा क्रिया बुद्ध्यर्थकधातोः वा भवेत्, गत्यर्थकधातोः वा भवेत्, बुद्ध्यर्थकधातोः वा भवेत्, प्रत्यवसानार्थधातोः वा भवेत्, शब्दकर्मार्थपरस्य धातोः वा भवेत्, अथवा अकर्मकस्य कस्यचित् धातोः वा भवेत् इति। अस्माभिः सद्य यदुदाहरणम् उक्तं खलु, पठति पाठयति, छात्रः पठति छात्रं पाठयति, तत्र पठधातुः अत्र केषु अर्थेषु अन्तर्भवेत् इति पश्यन्तु सकृत्। इत्येतत् कर्मार्थे शब्दकर्मा अस्ति अयं धातुः। पठनसमये कश्चन शब्दः भवत्येव खलु, अतः इति अत्र कश्चन विशेषः उक्तः। सरलतया उदाहरणे प्रवृत्तिः दर्शिता। इदानीं वयं साक्षात् अग्रे श्लोकद्वयमाध्यमेन यानि सार्धद्वयश्लोकमाध्यमेन यानि उदाहरणानि अस्य सूत्रस्य उक्तानि वर्तन्ते ग्रन्थकारेण, तानि उदाहरणानि वयं पठिष्यामः। अतः कथं व्याख्याता अग्रे विषये नयन्नस्ति, उदाहरणप्रपञ्चे अस्मान् प्रवेशयन्नस्ति इति तमेव पठन्तः अग्रे गच्छामः। आदौ सूत्रार्थं सरलीकृत्य कथयन्नस्ति। कथयति, णौ अनुत्पन्ने सति शुद्धधातुवाच्यां क्रियां प्रति यः कर्ता सः ण्यन्तधातुवाच्यां प्रयोजकव्यापारात्मिकां क्रियां प्रति कर्मसंज्ञकः स्यादित्यर्थः। एतावता भवद्भिः यत् श्रुतं तत् श्रुत्वा अस्याः पङ्क्तेः नाम सूत्रार्थः यः व्याख्यात्रा स्वपक्षात् सरलतया उक्तः वर्तते तस्य अर्थम् अवगतवन्तः स्युः। पुनः वदामि समन्वयन पूर्वकं। णौ अनुत्पन्ने सति नाम अण्यन्तावस्थायां छात्रः पठति इति अवस्थायां शुद्धधातुवाच्यां क्रियां प्रति यः कर्ता, अर्थात् छात्रः पठति इत्यत्र शुद्धः मूलधातुः पठ यः वर्तते सः वर्तते, सः धातुः विकृतिं न प्राप्तवान् अस्ति इति भावः। यः कर्ता नाम छात्रः इति यः कर्ता सः ण्यन्तधातुवाच्यां प्रयोजकव्यापारात्मिकां क्रियां प्रति, इदानीं अध्यापकः पाठयति इत्यत्र प्रयोजककर्ता वर्तते अध्यापकः। अतः णिजन्तः अत्र च धातुः वर्तते पाठि इति, पठधातुः णिच प्रत्ययः क्रियते पाठि इति भवति। तादृशधातुवाच्यां प्रयोजकव्यापारात्मिकां क्रियां प्रति, प्रयोजकद्वारा या क्रिया क्रियते तां क्रियां प्रति कर्मसंज्ञकः स्यात्। कः? सः। सः कः? शुद्धधातुवाच्यां क्रियां प्रति यः कर्ता छात्रः इति भावः। एवं खलु इति कश्चन विशेषः अत्र उक्तः। समीचीनम्। अग्रे कथयति, नाम सरलतया एतावता सूत्रार्थो बोधितः तावदेव। अग्रे कथयति, क्रमेण उदाहरति शत्रून् इति। कथयति, शत्रून् अगमयत् स्वर्गं वेदार्थं स्वानवेदयत्, आशयच्चामृतं देवान् देवम् अध्यापयद्विधिम्, आसयत् सलिले पृथ्वीं यः समे श्रीहरिर्गतिः इति पद्येन एतेन तत्र सर्वाणि अपि उदाहरणानि अस्य सूत्रस्य यावन्ति अपि भवन्ति तानि सर्वाणि अपि उदाहरणानि अत्र उदाहृतवान्। सम्यक्। तत्र क्रमशः कथम् अत्र किम् उदाहरणं कस्मिन् अर्थे सूत्रे उक्तेषु अर्थेषु कस्मिन् अर्थे अथवा केन अर्थेन किम् उदाहरणम् अत्र सम्बध्यते इति व्याख्याता अस्माकं कृते इदानीम् अग्रे बोधयन्नस्ति। वदति,
शत्रून् अगमयत् स्वर्गम् इति गत्यर्थकस्य उदाहरणं। गतिबुद्धिः गति गत्यर्थः एव सर्वादौ उक्तः खलु। कथयति शत्रवो युद्धे मृताः स्वर्गम् अगच्छन्। कः अगमयत्? तत्र अन्ते अस्ति खलु श्रीहरिर्मे गतिः। श्रीहरिः अगमयत् इति भावः। तद् कथयिष्यति, व्याख्याता अपि कथयिष्यति। तर्हि किं कथयति? शत्रवो युद्धे मृताः स्वर्गम् अगच्छन् तान् शस्त्रघातेन अगमयत् स्वर्गं सः श्रीहरिः मे गतिः इत्यत्र अन्वयः। नाम श्लोकस्य अन्ते तत्र सः श्रीहरिर्मे गतिः इत्यत्र अन्वयः वर्तते खलु। तर्हि अगमयत् इति लङ्लकारः वर्तते। शत्रवः स्वर्गं गच्छन्ति एवं खलु इत्यस्मिन् वाक्ये शत्रवः कर्तृरूपाः वर्तन्ते, कर्तारः वर्तन्ते। परन्तु यदि कोऽपि तेषां गमनं कारयति तदा एते एव शत्रवः अण्यन्तावस्थायां कर्तृरूपाः ये वर्तन्ते ते अण्यन्तावस्थायां कर्मरूपाः जायन्ते इति भावः। एवं खलु। अतः प्रकृते हरिः शत्रून् अगमयत् इति गमयति इति तु लटि, परन्तु अगमयत् इति लङि। शत्रवः स्वर्गं गच्छन्ति इति वर्तमाने यदि वदामः तर्हि वक्तुं शक्यते हरिः शत्रून् स्वर्गं गमयति, परन्तु लङ् अस्ति। तर्हि वस्तुतः अण्यन्तावस्थायां वाक्यं कथमत्र वक्तव्यं? शत्रवः स्वर्गम् अगमन्, लङि एव वक्तव्यं। तस्य णिचि हरिः शत्रून् स्वर्गम् अगमयत् इति एवं रीत्या वक्तव्यम्। एवं खलु। अग्रे कथयति अत्र गमेः अण्यन्तावस्थायां शत्रवः गमनक्रियां प्रति कर्तारः। एवं खलु। स्वर्गस्तु कर्म, अण्यन्तावस्थायां तु निजवाच्यां योजकव्यापारात्मिक, अत्र प्र इति योजनीयः मध्ये, प्रयोजक। कथयति अण्यन्तावस्थायां तु निजवाच्यां प्रयोजकव्यापारात्मिकां शस्त्रघातक्रियां प्रति घातयिता हरिः कर्ता। एवं खलु। शत्रवस्तु कर्म, तेषां कर्मत्वम् एतेन सूत्रेण केन? गतिबुद्धिवृत्तिवसानार्थशब्दकर्माकर्मकाणामणिकृतासनौ इत्यनेन। कथयति शस्त्रघातजन्या या क्रिया स्वर्गप्राप्तिः तदाश्रयत्वात्। नाम शत्रवः कर्म भवति, शस्त्रघातजन्या या क्रिया वर्तते स्वर्गप्राप्तिः तदाश्रयत्वं, नाम तदाश्रयभूताः शत्रवः वर्तन्ते इति भावः। अतः एतेषां कर्मत्वं भवति। कथयति एवञ्च हरिः प्रयोजककर्ता, शत्रवस्तु प्रयोज्यकर्तारः इति विषयः मया पूर्वमेव सरलतया उक्तः आसीत्। कथयति प्रयोजककर्तुः हरेः शाब्दं प्राधान्यम् अन्यान् अधीनत्वलक्षणं च अर्थप्राधान्यम् अस्ति इति। नाम कर्तुः हरेः अत्र प्राधान्यं वर्तते, नाम शब्दगतं प्राधान्यं वर्तते। अन्य अनधीनत्वलक्षणं च अर्थप्राधान्यम् अस्ति, नाम अन्यस्य अधीनत्वं तस्य नास्ति, अतः अर्थप्राधान्यम् अत्र वर्तते। नाम हरिः अत्र प्रधानो भवति इति भावः, प्रयोजककर्ता क्रियायाम् इति भावः। कथयति शत्रूणां तु अन्य अधीनस्वर्गप्राप्तिकर्तृत्वं प्रयोजकाधीनत्वात् गुणभूतमेव। अतः शत्रवः अत्र शत्रूणाम् अत्र गौणत्वं भवति, नाम प्रयोज्यकर्तृरूपाः ये वर्तन्ते शत्रवः। एवं खलु।
तेषां स्वर्गप्राप्तिकर्तृत्वं गौणत्वं भजते। अतः अन्येषाम् अनधीनत्वं यस्य वर्तते हरेः, एवं खलु, तस्य अत्र प्राधान्यं वर्तते इति भावः। अग्रे तद् प्रौढान् विचारान् कांश्चन कथयन् अस्ति। मूले उदाहरणसम्बद्धः विचारः तु यावान् अपेक्षितः सः तु सम्पन्नः। तथापि शृणुमः किं कथयति। कथयति लक्षणम् आर्थप्राधान्यं तु प्रयोज्यशत्रुगतकर्तृकस्य एव प्रयोजकव्यापारस्य प्रयोज्यस्वर्गप्राप्त्यर्थत्वादिति स्थितिः। शेषित्वलक्षणम् आर्थप्राधान्यं तु, आर्थप्राधान्यं यत् शेषित्वलक्षणं भवति, इदमत्र शेषत्वेन अत्र किम् एषः विवक्षितुम् इच्छति, विवक्षति इति तु द्रष्टव्यम्। अर्थप्राधान्यं तु नाम अर्थस्य प्राधान्यं तु प्रयोज्यशत्रुगतकर्तृत्वस्य एव, नाम प्रयोज्यशत्रुगतकर्तृत्वं कस्य वर्तते, हरेः वर्तते, तस्य एव भवति। नाम आहत्य अत्र विवक्षितमस्ति नाम आहत्य वाक्य अर्थप्राधान्यं तु हरिः भजते इति। नाम प्रयोज्यकर्ता प्रयोज्यशत्रुगतकर्तृत्वस्य भवति। तर्हि प्रयोज्यशत्रुगतकर्तृत्वं भवति। तर्हि हरेः इति न कथयति। एषः कर्मरूपाः, नाम प्रयोज्यकर्तृत्वेन कर्मरूपाः लब्धाः वर्तन्ते ये शत्रवः, तेषाम् आर्थप्राधान्यं कथयन् अस्ति। पुनः पठामः। लक्षणार्थप्राधान्यं तु प्रयोज्यशत्रुगतकर्तृत्वस्य, नाम प्रयोज्यशत्रुषु गतं वर्तते यत् कर्तृत्वं, नाम तेषु वर्तते यत् कर्तृत्वं तस्य एव भवति। कथयति प्रयोजकव्यापारस्य प्रयोज्यस्वर्गप्राप्त्यर्थत्वादिति स्थितिः। नाम प्रयोजकव्यापारः गमनं तस्य प्रयोज्यस्वर्गप्राप्त्यर्थत्वात्, तेन प्रयोज्यः यः वर्तते अत्र, अथवा प्रयोज्यरूपाः शत्रवः ये वर्तन्ते, तेषां स्वर्गप्राप्तिः कार्यते इति भावः। अतः आहत्य एते शत्रवः स्वर्गं गच्छन्तः सन्ति इति एतादृशः अर्थः प्रधानतया अत्र अवगतः भवति। प्रयोजकः यदि तान् प्रेरयन् अस्ति तर्हि अपि इति किमपि कथयन् अस्ति। पश्यामः अग्रे किं कथयति। तत्र अनधीनत्वलक्षणस्य अर्थप्राधान्यस्य शाब्दप्राधान्यस्य च प्रयोजकव्यापारे सत्त्वात्, नाम प्रयोजकः अन्यस्य अधीने न भवति, अतः तस्य शाब्दगतं प्राधान्यम् उच्यते। वस्तुतः क्रियागतं प्राधान्यं तु तत्र प्रयोज्यकर्तृभूतानां शत्रूणामेव अस्मिन् वाक्ये इति भावः। कथयति सत्त्वात् तदनुरोधि शत्रुगतं कर्मत्वं कर्तुरीप्सितं कर्म इत्येव सिद्धम्। एवं खलु। तदेव अन्यः कश्चन विचारः अत्र वर्तते। पुनः पठनीयं। तत्र अनधीनत्वलक्षणस्य अर्थप्राधान्यस्य शाब्दप्राधान्यस्य च प्रयोजकव्यापारे सत्त्वात् तदनुरोधि शत्रुगतं कर्मत्वं कर्तुरीप्सितं कर्म इत्येव सिद्धं। नाम शत्रुगतं कर्मत्वम् अत्र कर्तुरीप्सितं कर्म इत्यनेन एव सिद्ध्यति भोः इति प्रतिपादयन् अस्ति। अतः नियमार्थमिदं सूत्रम्। अतः नियमार्थम् इदं सूत्रं भवति। कः नियमः अग्रे उच्यमानः अस्ति वा नियमः पश्यामः। निजर्थेन अपि निजर्थेनाप्यमानस्य प्रयोज्यकर्तुः यदि कर्मत्वं भवति तर्हि गत्यर्थादीनामेव इति। अस्य नियमस्य कृते इदं सूत्रम् उक्तं वर्तते। अन्यथा कर्तुरीप्सितं कर्म इत्यनेनैव कर्मत्वं सिद्धं भवति इति युक्तिभिः प्रतिपाद्यमानं वर्तते।
नियमः पुनः पठनीयः। णिजर्थेनापि अमानस्य इति विग्रहः खलु कर्तव्यः, अत्र सन्धिच्छेदः खलु कर्तव्यः। णिजर्थेनाप्यमानस्य, णिजर्थेन अपि अमानस्य प्रयोज्यकर्तुः यदि कर्मत्वं भवति तर्हि गत्यर्थादीनामेव, गत्यर्थादीनां धातूनां योगे एव भवतु, अन्येषां धातूनां योगे न भवतु इति एतस्य नियमस्य कृते इदं सूत्रम् आरब्धं वर्तते इति भावः। अमानस्य इत्यस्य अर्थस्तु द्रष्टव्यः। नैव तथा नास्ति णिजर्थेन अपि न, तथा नास्ति। पुनः वदामि, णिजर्थेन आप्यमानस्य। एवम्, अधुना मम बुद्धौ प्रकाशः आगतः। नाम अन्यथा कुर्वन् आसं, क्षन्तव्यः। णिजर्थेन आप्यमानस्य नाम प्राप्यमाणस्य, एवं खलु। क्रिया आप्तुम् इष्यते यत् तद् भवति खलु, कर्म इति पूर्वं पठितं खलु, तादृशः अर्थः अत्र कथ्यते। णिजर्थेन आप्यमानस्य, क्षणमेकम्, अत्र किञ्चित् लिखामि, अन्यथा आप्यमानस्य नाम अग्रिमपर्याये कदाचित् अहं क्वचित् पाठयन् भ्रमं न प्राप्नुयाम् इति एतदर्थं लिखन् अस्मि। अस्तु, णिजर्थेन आप्यमानस्य प्रयोज्यकर्तुः यदि कर्मत्वं भवति तर्हि गत्यर्थादीनामेव, गत्यर्थादीनां नाम अत्र परिगणिताः ये धातवः तेषामेव कथयति। तेन पाचयति देवदत्तेन इत्यादौ प्रयोज्यकर्तुर्न कर्मत्वम्, एवं खलु। किन्तु कर्तृत्वमेव पाचयति देवदत्तेन इति। यज्ञदत्तः पाचयति देवदत्तेन, तत्र अनुक्तत्वात् तृतीया वक्तव्या। यतोहि पचधातुः गत्यादिषु अर्थेषु नान्तर्भवति। अतः एतस्य नियमार्थम् इदं सूत्रम् आरब्धं वर्तते इति भावः। कथयति, तदेतत् हेतुमतिचैतिसूत्रभाष्यकैयटयोः स्पष्टम् इति मया नोच्यते भोः। व्याख्याता कथयति, एतद् भाष्यकारेण कैयटेन अपि तत्र उक्तं वर्तते इति। उक्तञ्च हरिणा किं गुणक्रियायां स्वातन्त्र्यात् प्रेषणे कर्मतां गतः नियमात् कर्मसंज्ञायाः स्वधर्मेण अभिधीयते इति। एवं खलु, स्वधर्मेण इति तृतीयया इत्यर्थः। व्याख्यायां कथेनस्ति, गुणक्रियायां स्वातन्त्र्यात् प्रेषणे कर्मतां गतः नाम गौणक्रिया यदा भवति तत्र स्वातन्त्र्यात् प्रेषणे कर्मतां गतः नाम प्रेषणादौ नाम ण्यन्तार्थे कर्मतां गतः नाम कर्मत्वं प्राप्तवान्। नियमात् कर्मसंज्ञायाः स्वधर्मेण अभिधीयते, स्वधर्मेण नाम तृतीयया अभिधीयते। व्याख्याता कथेनस्ति तृतीयया अभिधीयते नाम तृतीयया तस्य बोधः भवति। क्व पाचयति देवदत्तेन इत्यादिषु यज्ञदत्तः देवदत्तेन पाचयति इति, अत्र कर्मत्वं न भवति इति भावः। तर्हि देवदत्तः पचति, एवं खलु। अत्र मूलतः मुख्यः नाम शुद्धः धातुः वर्तते पचति इति। ण्यन्तावस्थायां सः शुद्धः धातुः नाम मूलतः यः धातुः भवति तथा न भवति ण्यन्तावस्थायाम्। अतः ण्यन्तावस्थायां विद्यमानधातोः कृते गुणक्रिया इति उच्यमानं वर्तते वा इति द्रष्टव्यं। गुणक्रियायां स्वातन्त्र्यात् प्रेषणे कर्मतां गतः नाम स्वातन्त्र्यात् तस्य स्वातन्त्र्यं वर्तते इति कृत्वा प्रेषणे नाम प्रेषणादौ नाम णिजन्ते कर्मतां गतः नाम कर्मत्वं प्राप्तवान्। नियमात् कर्मसंज्ञायाः स्वधर्मेण अभिधीयते, कर्मसंज्ञायाः स्वधर्मेण नाम तृतीयया सह कर्मतां गतः प्रयोज्यकर्ता
करणत्वेन तत्र करणत्वेन तृतीयां प्राप्नोति नैव नैव कर्तृत्वमेव तस्य परन्तु अनुक्तत्वात् तृतीयां प्राप्नोति इति भावः इति भर्तृहरेः कारिकायाः एषः अत्र आशयः ईषद्गृहीतः विस्तरेण तु साधनसमुद्देशः एव नाम नाम तत्र वाक्यपदीयसाधनसमुद्देशं दृष्ट्वैव तत्र इतः प्राक्तनान् श्लोकान् अपि पठित्वा अत्रत्यम् एतं श्लोकमपि पठित्वा वयम् अर्थस्पष्टतां कर्तुं कदाचित् शक्नुयाम। कथयति एवञ्च स्वर्गकर्मकं शत्रुनिष्ठं यद्गमनं तदनुकूलः यन्निष्ठः व्यापारः सः श्रीहरिः मे गतिरिति वाक्यार्थः। नाम एवम् एतादृशः वाक्यार्थः अत्र जायते। एवं बोधः अत्र शत्रून् अगमयत् स्वर्गम् इत्येतस्य जायते इति भावः। एवमग्रे प्यूह्यं नाम अन्यानि उदाहरणानि यानि वयमत्र द्रक्ष्यामः तेषाम् उदाहरणानामपि अग्रे अर्थः एवमेव अत्र अवगन्तव्यः इति उच्यते। एवं किल अग्रे कथयति आम् तर्हि गत्यर्थकस्य एकम् उदाहरणमिदम् अस्माभिः पठितम्। एवमेव अन्ये यदि केचन गत्यर्थकाः धातवः वर्तन्ते तेषामपि वयम् एवं प्रयोगान् कर्तुं शक्नुमः। एवं खलु एवमग्रेप्युह्यं नाम अग्रेपि एवमेव ऊहा कर्तव्या नाम बोधः विषये अथवा सिद्धान्तविषये अग्रिमेषु उदाहरणेषु अपि चिन्तनीयं। सम्यक् गत्यर्थविषये चर्चा कृता। इदानीम् अग्रिमः अर्थः अस्ति बुद्ध्यर्थः बुद्धिः इत्युक्तं खलु सूत्रे। अतः बुद्ध्यर्थविषये पश्यामः। तत्र व्याख्याता उदाहरणं प्रति इङ्गितं करोति। वेदार्थं स्वानवेदयत् इति मूले अस्ति खलु वेदार्थं स्वान् अवेदयत् एवं खलु कथयति च बुद्ध्यर्थधातोरुदाहरणं बुद्ध्यर्थधातोः इदम् उदाहरणं भवति इति। वेदार्थं स्वान् अवेदयत् तत्र स्वान् स्वे अत्र के नाम स्वकीयाः जनाः ये वर्तन्ते बान्धवाः ज्ञातयः वा तथा रीत्या अत्र अवगन्तव्यम्। आम् तर्हि तत्र स्वशब्दात् स्वजनाः एव तत्र अवगन्तव्याः। अस्तु वेदार्थं स्वान् अवेदयत् अवेदयत् इति तदेव लङः प्रयोगः वर्तते। कः श्रीहरिः श्रीहरिः वेदानाम् अर्थं स्वजनान् अवेदयत् नाम बोधितवान् इति भावः। एवं खलु विदज्ञाने इति धातुः वर्तते। ज्ञानं च बुद्धिविषयः भवति। ज्ञानं च बुद्धिविषयत्वं भजते। एवं खलु अतः अस्तु व्याख्याता कथयति स्वशब्दः आत्मीयपरः मूले एव खलु कथयन् व्याख्याता एव खलु कथयन् अस्ति। कथयति स्वे स्वकीयाः विधिप्रमुखाः वेदार्थम् अविदुः इति। अविदुः इति विद् धातोः लङ्लकारे बहुवचने प्रयोगः भवति। वेदार्थम् अविदुः तान् हरिः वेदार्थम् अवेदयत् इति। एवं खलु ये नाम तत्र स्वे वेदार्थम् अविदुः इति अस्ति अण्यन्तावस्थायां वाक्यं। तत्र लङ्लकारस्य क्रियापदमिदं भवति। तान् हरिः वेदार्थम् अवेदयत्। अत्र अधुना प्रयोजककर्ता हरिः प्रयोज्यकर्तारः स्वे सर्वनामशब्दः भवति। स्वमज्ञादि अथवा स्वाहा अज्ञातिधनाख्यायाम् इति खलु उच्यते।
पठिष्यते नैव पठितम् अस्माभिः पूर्वम्। अस्तु, तर्हि स्वजनाः ये सन्ति ते वेदार्थम् अविदुः इति अण्यन्तावस्थायां वर्तन्ते। स्वजनाः ये अथवा तत्र स्वे ये वर्तन्ते ते अण्यन्तावस्थायां कर्म सम्पद्यन्ते तावदेव। यतोहि बुद्ध्यर्थकः अत्र धातुः विद् इति प्रयुक्तः वर्तते, बुद्ध्यर्थक्रिया अत्र वर्तते। अतः हरिः वेदार्थम् अवेदयत् इति स्वान् तान् नाम तत्र उक्तं खलु स्वान् इति तेषां कर्मत्वं जातम् अनेन सूत्रेण कर्मत्वात् तत्र द्वितीया च लब्धा। स्वान् अवेदयत् एवं खलु कथ्यते। अत्र स्वेषां प्रयोज्यकर्तॄणां कर्मत्वम् एवं खलु। लट्लकारे अपि सरलतया एतद्वाक्यं भवन्तः ज्ञातुं शक्नुवन्ति। एकवचने च सरलतया मानवः भक्तः वेत्ति, ईश्वरः भक्तं वेदयति, तस्य वेदयति इत्यस्य एव लङि अत्र अवेदयत् इति वर्तते इति भावः। सम्यक्। इदानीम् अर्थभेदः एव, अन्यस्तु सर्वोपि विचारः पूर्वदेव वर्तते। सम्यक्। तदनन्तरम् अग्रे उदाहरणं कथयति। आशयच्चामृतं देवान् इति। हरिः देवान् अमृतम् आशयत् इति। व्याख्याता कथयति शब्दकर्मण उदाहरणमिदम् असङ्गतम्, एतत् परिष्कुर्वन्तु किञ्चित्। प्रत्यवसानार्थकस्य उदाहरणम् इदम् इति वक्तव्यम्। प्रत्यवसानार्थकस्य तु शब्दकर्मणः तु उदाहरणम् अग्रे आगमिष्यति। इतः अग्रिमम् उदाहरणं तद् वर्तते। इदम् उदाहरणं तु प्रत्यवसानार्थस्य उदाहरणं वर्तते। प्रत्यवसानं नाम भक्षणम् इति पूर्वं स्पष्टतया उक्तमेव। एवं खलु कथयति। नाम अण्यन्तावस्थायां वाक्यं कथयति देवाः अमृतम् आश्नन् इति। मानव अस्य लटि कथं देवाः अमृतम् अश्नुवन्ति एवं खलु। अश्नन्ति अश्नाति अश्नीतः अश्नन्ति इति अस्ति प्रायः क्रियापदं लटि। तस्य लङ्लकारे अस्ति अण्यन्तावस्थायां किं देवाः अमृतम् आश्नन् अर्थात् खादितवन्तः। आश्नन् भक्षणार्थकः अत्र धातुः अश इति। तान् हरिराशयदित्यर्थः। हरिः तान् आशयत्। तर्हि अत्र पश्यन्तु, अण्यन्तावस्थायां देवाः कर्तृरूपाः ये वर्तन्ते ते अण्यन्तावस्थायां कर्मत्वं प्राप्नुवन्ति। अतः आशयत् इति भवति। वानवः अग्रे तर्हि एतत् नैव प्रत्यवसानार्थक क्रियासन्दर्भे उदाहरणं सम्पन्नम्। एवमेव अन्येपि भक्ष खाद खद इत्यादयः अन्येपि धातुपाठे ये भक्षणार्थाः धातवः अवलोक्यन्ते ये तान् धातून् अपि पुरस्कृत्य एवं रीत्यैव वाक्यप्रयोगः कर्तुं शक्यः। समीचीनं। ततः इदानीमस्ति अग्रे शब्दकर्मणः उदाहरणम् इति अधुना वक्तव्यम्। किं कथयति व्याख्याता वेदमध्यापयद्विधिम् इति। इतः नाम एतद् उदाहरणम् अग्रिमपाठे द्रक्ष्यामः। इतः आरभ्य अग्रे च वयं पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयीन् नमस्कृत्य दुक्तिः परिभाव्य च
वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र कारकप्रकरणस्यास्य अस्माकं क्रमे 10मः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।